वन्दे राजावर्णो ध्रुवं देवो बृहस्पतिः ध्रुवं इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च चित्रकण्ठाय च नमः कवज्ञने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च त्रिविष्टाय च नमो भेडश्रवाय च मते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेशाधिराय च नमः शीघ्रियाय च शशीभ्याय च नमः ऊर्ण्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च शतमानं भवति शतायुः पुरुषश्चेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धनं धान्यं वशं बहुपुत्रलाभं शतं वत्सरं दीर्घायुः श्री वरलक्ष्मी देवी दिव्यानुग्रहप्रसादबलसिद्धिरस्तु तथास्तु श्री महालक्ष्मी दिव्यानुग्रहद्वारा सर्वदा सर्वकार्येषु दिग्विजयप्राप्तिरस्तु राजकीयेषु उन्नतस्थानप्राप्तिरस्तु तथास्तु।